ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं भरते कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतो वन्दे भगवन्तौ पुनः पुनः। सदाशिवसमारम्भां शङ्करं शङ्कराचार्यं went back. श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारती तीर्थविद्यारण्यमुनीश्वरौ नत्वा श्रीभारती तीर्थ विद्यारण्यमुनीश्वरो अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पञ्चदशीं कैवल्यपदसिद्धये षष्ठोऽध्यायः चित्रदीप प्रकरणम्। श्लोक परोक्षेति विद्याद्वेधा विचारजा। परोक्षा च परोक्षेति विद्या वेधा विचारजा। तत्र परोक्षविद्याप्तौ विचारोऽयं समाप्यते। तत्र परोक्षविद्याप्तौ विचारोऽयं समाप्यते। अस्ति ब्रह्मेति चेद्वेद परोक्षज्ञानमेव तत्। अस्ति ब्रह्मेति चेद्वेद परोक्षज्ञानमेव तत्। अहं ब्रह्मेति चेद्वेद साक्षात्कारः स उच्यते।
अहं ब्रह्मेति ब्रह्मेति चेद्वेद चेद्वेद साक्षात्कारः साक्षात्कारस्य स उच्यते। उच्यते। तत्साक्षात्कारसिद्ध्यर्थम् आत्मतत्त्वं विविच्यते। तत्साक्षात्कारसिद्ध्यर्थम् आत्मतत्त्वं आत्मतत्त्वं विविच्यते। विविच्यते। येनायं सर्वसंसारात् सद्य एव विमुच्यते। येनायं येनायं सर्वसंसारः सर्वसंसारात् सद्य सद्य एव विमुच्यते। विमुच्यते। एतत्पर्यन्तं दृष्टवन्तः। गतश्लोकेषु विद्यारण्यमुनिः उक्तवान् यत् आत्मा नित्य शुद्ध मुक्त स्वभावः असंसारी आत्मा तदात्मनि संसारस्य कल्पना एव अविद्या इति। अविद्या का इति अविद्यायाः परिभाषा उक्ता। संसारः कस्य संसारः? आत्माभासस्य जीवस्य संसारः। अतः न तु आत्मवस्तुनः इति यः बोधः भवति सा एव विद्या। अविद्या विद्यया एव निवर्तते। एषा विद्या कथं लभ्यते? तदुक्तं शास्त्रविचारेण। शास्त्रमेव प्रमाणम्। गुरुमुखात् उक्तरीत्या शास्त्रविचारेण विद्या लभ्यते। अतः शास्त्रविचारः आत्मविचारः। अतः विचारयेत्। कदा? सदा विचारयेत्। कस्य? जगज्जीव परात्मनः स्वरूपं विचारयेत्। सदा विचारयेत्। विचारं कृत्वा किं भवति? जीवभाव जगद्भावानां बाधः भवति। जीवभाव जगद्भाव बाधे सति आत्मा एव स्वात्मा एव अवशिष्यते। जीवभाव जगद्भावयोः बाधः कः इत्युक्ते जीवभाव जगद्भावयोः अप्रतीतिः न बाधः, किन्तु मिथ्यात्वनिश्चयः। दृश्यमानम् इदं जगत् विश्वं दर्पण दृश्यमान नगरी तुल्यम् इदं जगत् मिथ्या। पारमार्थिक ब्रह्म एव सत्यं। नामरूपात्मक जगत् मिथ्या इति विचारेण जगज्जीव बाधः भवति। बाधे सति आत्मा एव परमात्मा एव शिष्यते अवशिष्यते। परमात्मा एव सत्यः, आत्मा सत्यः इति दृढनिश्चयः एव सत्यत्व तत्सत्यत्व विनिश्चयः इति उक्तम्। अतः विचारात् या जायते सा विद्या, विचारजा विद्या, सा द्वेधा भवति, परोक्षा च अपरोक्षा च इति। तत्र परोक्ष विद्या प्राप्तौ सत्याम् विचारः समाप्यते। विचारस्य समाप्तिः कदा इति पृच्छेत् तत्र परोक्ष विद्या प्राप्तौ सत्याम् विचारः, अयं विचारः शास्त्रविचारः आत्मविचारः समाप्यते। अपरोक्षानुभूत्यनन्तरं
विचारः कर्तव्यः वा न, किं प्रयोजनम्? अपरोक्षविद्या प्राप्त्यनन्तरं विचारः न आवश्यकः, विचारस्य समाप्तिः भवति। अनन्तरम् आचार्येण उक्तं यत् ब्रह्म अस्ति इति ज्ञानं परोक्षज्ञानं भवति। तद्ब्रह्म अहमस्मि इति ज्ञानम् अपरोक्षज्ञानं, सः साक्षात्कारः इत्युक्ते अपरोक्षज्ञानम् उच्यते। परोक्षज्ञानम् अपरोक्षज्ञानं, परोक्षा विद्या अपरोक्षा विद्या। तत् साक्षात्कार सिद्ध्यर्थम् एव शास्त्रेण आत्मतत्त्वं विविच्यते। विविच्य आत्मतत्त्वं विविच्य ज्ञायते, येन जीवः संसारात् विमुच्यते। सद्य एव विमुच्यते इति सद्यो मुक्तिः, जीवन मुक्तिः उक्तं। सद्यः एव जीवः, संसारी जीवः विमुच्यते। इदानीम् 18तमः श्लोकः। कूटस्थो ब्रह्मजीवेशा भित्त्येवं चतुर्विधा। कूटस्थो ब्रह्मजीवेश जीवेशा विद्येवं चिच्चतुर्विधा। महाकाशौ इतरेतर दोनों समास। घटाकाश महाकाशौ जलाकाशाभ्रखे यथा। घटाकाशमहाकाशौ जलाकाशाभ्रके यथा। कूटस्थः ब्रह्मजीवेशौ इति एवं, जीवेशाभित्येवं संधि विच्छेदं कृत्वा जीवेशौ इति एवं चित् चैतन्यं चतुर्विधा भवति। घटाकाश महाकाशौ जलाकाश अभ्रखे यथा। चैतन्यम आत्मा चैतन्यम एकमेव अद्वितीयं वर्तते। ब्रह्म चैतन्यम अद्वितीयम एकम, किंतु अविद्या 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 बुद्धि माया इत्यादिभिः उपाधिभिः तदेव चैतन्यम, तदेव ब्रह्म चैतन्यम उपाधिभिः व्यवहार अवस्थायां चतुर्विधा विभक्तं प्रतीयते। तदेव आचार्यः अत्र स्पष्टीकर्तुम् आकाश चतुष्टय दृष्टान्तम्, आकाश चतुष्टय दृष्टान्तम् आचार्यः अत्र उपस्थापयति। अत्र दृष्टान्तः आकाश दृष्टान्तः, दार्ष्टान्तः चित् चैतन्यम्। प्रथम श्लोकस्य प्रथम वाक्यं दार्ष्टान्तः, दार्ष्टान्तम् उक्तम् प्रथमवाक्ये। प्रथमार्धे, उत्तरार्धे दृष्टान्तम् उक्तम्। आकाश दृष्टान्तम् दृष्टान्तः उक्तः आचार्येण, दृष्टान्तः उक्तः उत्तरार्धे, श्लोकस्य उत्तरार्धे। इदानीं दृष्टान्तं पश्यामः। पश्यतु उत्तरार्धे किमुक्तम् इति। आकाशस्य भेदाः कृताः।
कीदृशाः कति भेदाः चत्वारः भेदाः घटाकाशः महाकाशः जलाकाशः अब्रखम् अब्रखम् अथवा मेघाकाशः घटाकाश महाकाश जलाकाश मेघाकाशाः इति चत्वारः भेदाः सन्ति आकाशस्य तदेव उक्तं चतुर्विधा चत्वारः विधाः यस्य सः चतुर्विधाः आकाशदृष्टान्तस्य आकाशस्य चत्वारः भेदाः तद्वत् चितः चैतन्यस्यापि दृष्टान्तस्य चैतन्यस्य चत्वारः भेदाः दृष्टान्ते चत्वारः आकाशाः उक्ताः प्रथमः घटाकाशः घटाकाशः इत्युक्ते कः यः आकाशः इत्युक्ते स्पेस् आकाशः स्पेस् यः आकाशः घटादिना परिच्छिन्नः भवति सः आकाशः घटाकाशः यद्यपि आकाशः सर्वव्यापी आकाशः एकः एव तथापि चत्वारः इव प्रतीयते प्रथमः घटाकाशः यः आकाशः घटादिना घट उपादिना परिच्छिन्नः भवति सः आकाशः घटाकाशः सः घटाकाशः महाकाशात् भिन्नः वा न महाकाशात् न भिन्नः किन्तु घटाकाशः घट उपाधिकृतः आकाशः घट उपाधिना परिच्छिन्नः इव भासते सः आकाशः घटाकाशः महाकाशः अपरिच्छिन्नः महाकाशः अस्ति आकाशः अपरिच्छिन्नः एव महाकाशः सर्वव्यापी यः सर्वव्यापी यस्य अवयवाः न सन्ति यः उपाधिभिः घटादिभिः उपाधिभिः न आवृतः सः आकाशः महाकाशः जलाकाशः अनन्तरं जलाकाशः कल्पयतु घटे जलम् अस्ति घटे जलम् अस्ति घटस्थिते जले यः आकाशः आकाशे नक्षत्राणि सन्ति आकाशस्य वर्णः नीलम् अस्ति नीलः अस्ति वर्णः अतः घटस्थिते जले नीलवर्ण सहित आकाशः नक्षत्रादिभिः सह यः आकाशः प्रतिबिम्बितः दृश्यते जले घटस्थिते जले सः आकाशः जलाकाशः इति उच्यते घटे जलम् अस्ति तस्मिन् जले आकाशस्य यः प्रतिबिम्बः लभ्यते सः आकाशः यस्य आकाशस्य प्रतिबिम्बं लभ्यते सः आकाशः जलाकाशः इति तृतीयः आकाशः चतुर्थ आकाशः अब्रखम् अब्रख इत्युक्ते किम् अपः बिभर्ति इति अब्रः
अभ्रः इति युक्ते मेघः क्लौड, अपः बिभर्ति इति अभ्रकः, that which holds water, clouds, jalamuk, payomuk, अभ्रकं मेघाकाशः। मेघाः कुत्र अस्ति? मेघाः गगने अस्ति, गगने विद्यमानेषु मेघेषु। मेघाः तु सूक्ष्म जल बिन्दवः एव मेघाः। मेघाः मेघेषु याः सूक्ष्म जल बिन्दवः सन्ति, तासु प्रतिबिम्बितः आकाशः अभ्रकाश, अभ्रक अथवा मेघाकाशः इति उच्यते। अभ्रकम् अथवा मेघाकाशः। That akasha which is reflected in the cloudlets is called meghakashaha अथवा अभ्रकम् इति चत्वारः आकाशः। घटाकाश, महाकाश, जलाकाश, अभ्रकम्। अभ्रकम् अथवा मेघाकाशः। मेघेषु प्रतिबिम्बितः आकाशः। मेघेषु कथं मेघेषु आकाशस्य प्रतिबिम्बः लभ्यते? मेघाः तु सूक्ष्मजल बिन्दवः एव, अतः जलबिन्दुषु यः आकाशः लभ्यते सः आकाशः मेघाकाशः अथवा जल अथवा अभ्रकम्। इदानीं प्रथम पूर्वार्धे किमुक्तं? कूटस्थो ब्रह्मजीवेशौ इति। यथा आकाशः चत्वारः तथा एव चितः अपि चतुर्विधा भवति। कूटस्थचित्, ब्रह्मचित्, जीवचित्, जीवेशौ ईश्वरचित्, ईशचित् इति चतुर्विधा। कूटस्थ ब्रह्म जीवेशौ इति एतदेव दृष्टान्तः। दाष्टान्तः घटाकाश, महाकाश, जलाकाश, मेघाकाशाः। कूटस्थचित्, कूटस्थचित् कूटस्थचैतन्यं। कूटस्थः इत्युक्ते कः? शरीरे बुद्धेः यत् साक्षी चैतन्यम्, अधिष्ठानभूतं साक्षी चैतन्यं वर्तते सः कूटस्थः इति उच्यते। व्यष्टिशरीरे व्यष्टिशरीरे बुद्धिः अस्ति। बुद्धेः बुद्धिः इत्युक्ते अन्तःकरणम्। अन्तःकरणे अधिष्ठानभूतं यत् चैतन्यं, साक्षी चैतन्यं वर्तते सः कूटस्थः। चैतन्यम् obtained in the चैतन्यं which is अधिष्ठानम् obtained in the अन्तःकरणम्। कूटस्थचित्। कूटस्थचित् कूटस्थचित् अपरिवर्तनीयं भवति। कूटस्थचित् न तु विकारी, अविकारी। कथम् अविकारी? घटस्य नाशे अपि घटाकाशः यथा न नश्यति तद्वत् बुद्ध्यादि उपादीनां विनाशे अपि साक्षी अस्ति एव, निर्विकारः एव तिष्ठति साक्षी कूटवत्। अतः एव कूटस्थः इति उच्यते। कूटस्थचैतन्यम्। कूटः कूटवत् निर्विकारः तिष्ठति इति कूटस्थः। कूट इत्युक्ते एन्विल्। यथा लोहाकारः
उपय लोकाकार उपयुक्तवान् कूटः anvil. Ironsmith uses the kuta, this anvil, to shape iron pieces, iron bars. It changes it beats the iron rods, hot iron rods, keeping that on the anvil. But anvil doesn't undergo any change. Samanaha bhavati. Only the iron rods are beaten and made into some shape. Kutaha, this kutaha tishtati, nirvikaraha tishtati. Yasmin कूटे यः लोगः भवति तस्मिन् एव विकारः आनयति लोहकारः, किन्तु कूटः निर्विकारः भवति सदा। तद्वत् अस्मिन् शरीरे अंतःकरणे प्रतिबिम्बितम् अंतःकरणे यत् चैतन्यं लभ्यते, साक्षी चैतन्यं, तच्चैतन्यं सदा अपरिवर्तनीयं भवति, निर्विकारं भवति। तस्य नाम एव कूटस्थ चैतन्यम्। कूटवत् निर्विकारः तिष्ठति, अतः कूटस्थ चैतन्यं, कूटस्थ चित्। अनन्तरं ब्रह्म चैतन्यं। कूटस्थ चैतन्यस्य कूटस्थ इति नाम व्यष्टि शरीर दृष्ट्या चैतन्यस्य कूटस्थम् इति नाम। समष्टि जगतः समष्टि शरीर दृष्ट्या चैतन्यस्य ब्रह्म इति नाम। समष्टि जगत अस्ति, समष्टि तदेव ईश्वरस्य शरीरम्। इदं जगत् ईश्वरस्य शरीरम्। समष्टि जगतः अधिष्ठानभूतं यत् चैतन्यं वर्तते, तच्चैतन्यं देशकालवस्तु परिच्छेदशून्यं भवति, सर्वव्यापी। तदेव परमतत्त्वं भवति, तच्चैतन्यं ब्रह्मचैतन्यम्। अतः समष्टि उपाधि दृष्ट्या चैतन्यस्य नाम ब्रह्म, व्यष्टि उपाधि दृष्ट्या चैतन्यस्य नाम कूटस्थ इति। अतः कूटस्थचित् ब्रह्मचित्। अनन्तरं जीवः। जीवः व्यष्टि बुद्धौ अंतःकरणे कूटस्थ चैतन्यस्य यः आभासः प्रतिबिम्बः भवति, सः चिदाभासः, रिफ्लेक्टेड कॉन्शियसनेस, चिदाभासः चिदाभासः एव अंतःकरणेन सह मिलित्वा जीवः इति उच्यते। अयं जीवः एव कर्ता भोक्ता इति भूत्वा संसरति। चैतन्यस्य कूटस्थ चैतन्यस्य यः आभासः प्रतिबिम्बः, सः अंतःकरणेन सह मिलित्वा जीवः इति उच्यते। तस्य नाम जीवचैतन्यं, जीवः, जीवचित् इति। जीवचित् व्यष्टि चिदाभासा इस् जीवः। व्यष्टि चिदाभासा जीवः। समष्टि तद्वत् समष्टि चिदाभासः ईशः, ईश्वरः। समष्टि मायायां व्यष्टि अंतःकरणे यः कूटस्थ चैतन्यस्य यः आभासः भवति, सः चिदाभासः जीवः इति उच्यते। तद्वत् समष्टि मायायाम् ईश्वरस्य शरीरं माया ईश्वरस्य उपाधिः, माया उपाधिः,
समष्टि मायायां यः चैतन्य यस्य चैतन्यस्य आभासः भवति सः ईश्वरः, सः सर्वज्ञः, सः एव जगत्कर्ता, जगत् स्रष्टा, नियन्ता इति चितः चतुर्विधा भवति। कूटस्थः, कूटस्थचित्, ब्रह्मचित्, जीवचित्, ईशचित्। अत्र पश्यतु, कूटस्थचित् यथा दाष्टान्ते घट आकाशः वर्तते तद्वत् भवति। दृष्टान्तस्य दृष्टान्तस्य आकाशदृष्टान्तस्य चत्वारः भेदाः दाष्टान्तस्य अपि। इदानीं प्रत्येकं भेदस्य कः सम्बन्धः पश्यतु। कूटस्थः घटाकाशस्थानीयः, कूटस्थ चैतन्यम् is comparable to Ghatakasha. What is Ghatakasha? Akasha, which is obtained in the Ghata. Ghatadina parichinnah Akasha, Ghatakasha. So Kutastha Chit comparable to Ghatakasha. And Brahmachit Mahakashastaniyaha Staniyam Brahmachit. What is Mahakasha? That Akasha which is Sarvavyapi, Aparichinnam, Aparichinnaha Akashaha, Sarvavyapi Mahakashaha. Brahmachit is comparable to Mahakasha. Then Jivaha Jalakashastaniyaha. Akasha which is obtained in the reflected in the water in the pot. That is Jalakasha. Jivachit is comparable to that. Jalakashastaniyaha Jivachit. Ante Ishvaraha, which is Abrakastaniyaha. Abrakastaniyaha Staniyam Jiva Ishvarachit. Ishvara, which is obtained, the Maya Upadhi, is comparable to the Akasha, which is obtained in the clouds, in the Megha. So iti दृष्टान्त दाष्टान्तयोः सम्बन्धः ज्ञातव्यः। अतः आचार्येण अत्र उक्तं यथा येन प्रकारेण, इत्युक्ते लोके दृश्यते, येन प्रकारेण लोके दृश्यते घटाकाश महाकाशौ। घटाकाशः महाकाशः, घट आकाशः, घट अवच्छिन्न आकाशः घटाकाशः, अपरिच्छिन्न आकाशः महाकाशः, घटेन अवच्छिन्न आकाशः घटाकाशः। मध्यमपदलोपी समासः। महाञ्च असौ आकाशः महाकाशः, घटाकाशश्च महाकाशश्च घटाकाश महाकाशौ इति द्वन्द्वसमासः। यथा घटाकाश महाकाशौ जलाकाशाभ्रके, जलाकाशः घट जल प्रतिबिंबित आकाशः जलाकाशः। अभ्रकम् इत्युक्ते मेघ जल प्रतिबिंबित आकाशः अभ्रकम् इति। घटजले प्रतिबिंबितः आकाशः घटाकाशः। अभ्रे मेघे खम् आकाशः, यः आकाशः लभ्यते तस्य नाम अभ्रकम्। मेघस्थ जल कणेषु प्रतिबिंबितः आकाशः अभ्रकम् अथवा मेघाकाशः। जलाकाशश्च अभ्रकं च गलाकाशाभ्रके इत्यत्र द्वन्द्वसमासः, नपुंसक रूपम्। द्वन्द्वतत्पुरुषयोः उत्तरपदं प्रधानम्। अतः जलाकाशाभ्रके न तु जलाकाशाभ्रकौ। घटाकाशश्च महाकाशश्च इतरेतर द्वन्द्वसमासः घटाकाश महाकाशौ भवति, न तु घटाकाश महाकाशः। जलाकाश काशश्च अभ्रकं च जलाकाश अभ्रके।
जलाकाशाभ्रके ता फलं फले इति दृष्टान्तः। यथा दृष्टान्तः तद्वत् दाष्टान्तः एवमेव दाष्टान्तिके अपि कूटस्थः, कूटस्थम् इत्युक्ते बुद्धि अधिष्ठानभूता चित्, निर्विकार चित् कूटस्थः। जगदधिष्ठानभूतं सर्वव्यापकं चित् चैतन्यं परमचैतन्यम्। अतः कूटस्थः ब्रह्म जीवेशौ, जीवश्च ईशश्च जीवेशौ। सः जीवः बुद्धि प्रतिबिंबित चैतन्यं चिदाभासः एव जीवः, माया प्रतिबिंबित चैतन्यम् ईश्वरः। अतः जीवेशौ इति शुद्धं चैतन्यं चतुर्विधा चतुष्प्रकारा भवति। चतुर्चत्वारः प्रकाराः यस्याः सा चतुर्विधा भवति इति। यथा घटाकाश जलाकाशादयः वस्तुतः महाकाशात् न भिन्नाः भवन्ति, तथा एव कूटस्थ जीव ईश्वराः ब्रह्मणः भिन्नाः न सन्ति। उपाधि निवृत्तौ विचारं कृत्वा उपाधि मिथ्या इति निश्चिते सति शुद्धं चैतन्यमेव अवशिष्यते। चैतन्यमेव अवशिष्यते। यथा आकाश एव अस्ति तद्वत् चित् एव अस्ति इति आचार्येण अत्र उक्तमस्ति। इदानीं टीका पश्यतु। चिदात्मानः पारमार्थिकम् एकत्वं निश्चेतुं व्यवहारदशायां प्रतीयमानं चैतन्यभेदम् उपदिशति कूटस्थ इति। किमर्थम् एतावत् भेदाः कल्पिताः? पारमार्थिकम् एकत्वम् इति निश्चेतुं व्यवहारदिशायां प्रतीयमानस्य चैतन्यस्य भेदाः तु कल्पितभेदाः। पारमार्थिकदृष्ट्या एकम् एव इति आचार्यः दृष्टान्तद्वारा उपदिशति। तदेव उपदिशति कूटस्थ इति। एकस्याः चितेः चातुर्विद्ये दृष्टान्तम् आह। चित् तु एकमेव, अतः एकस्याः चितेः चातुर्विद्यं, 4 types, 4-fold, तदर्थमेव दृष्टान्तम् आह घटाकाशो इति। इदानीं नेक्स्ट श्लोक। जलाकाशः कः इति अग्रिमश्लोके आचार्यः उक्तवान्। 49तम श्लोके घटावच्छिन्नखे नीरं यत्तत्र प्रतिबिम्बितः। घटावच्छिन्नखे नीरं यत्तत्र प्रतिबिम्बितः साब्रनक्षत्र आकाशो जलाकाश उदीर्यते। साभ्रनक्षत्र आकाशो जलाकाश उदीर्यते। I hope you followed. दृष्टान्ता दृष्टान्ता। पूर्वश्लोके किम् उक्तम्? आकाश चतुष्टयस्य दृष्टान्तः संक्षेपरूपेण उक्तः। अत्र आचार्येण उक्तं यत् जलाकाशः कः, जलाकाश नाम कः इति। घटावच्छिन्नखे यत् नीरं साभ्रनक्षत्र आकाशः तत्र प्रतिबिम्बितं
सः जलाकाशः इति ईर्यते। कश्चन घटः अस्ति, घटः जलेन पूर्णः भवति। घटः अस्ति, घटे जलम् अस्ति, घटः जलेन पूर्णं भवति। तत्र घटस्य अन्तः विद्यमानः आकाशः, अवकाशः, स्पेस, घटाकाशः। प्रथमः घटाकाशः। द्वितीय अंशः अस्ति घटेन पूरितं जलं। घटे पूरितं, क्षम्यतां, घटे पूरितं जलं, घटे घटे स्थितं जलं, तदुपाधिः, सा उपाधिः, तत् उपाधिः भवति। घटे स्थितं जलम् उपाधिः भवति। आकाशस्य प्रतिबिम्बः तत्र भवति जले। तस्मिन् जले एव दृश्यमानः आकाशस्य आभासः, रिफ्लेक्शन, प्रतिबिम्बः जलाकाशः। घटाकाशः, घटे यः आकाशः अवकाशः लभ्यते सः आकाशः घटाकाशः। यदा तस्मिन् घटे जलं पूरितं भवति, तस्मिन् घटे जलं पूरितं भवति, तदा तस्मिन् जले यः आकाशः, यस्य आकाशस्य प्रतिबिम्बः लभ्यते, आभासः लभ्यते, सः आकाशः जलाकाशः। What is jalakasha? Akasha which is obtained in the water of the pot. Akasha which is reflected in the water kept in the pot. घटे स्थिते जले केवलं न जलं न दृश्यते. You don't see just water in the pot. You see the reflection also. आकाशस्य नीलवर्णः दृष्टः शुद्ध जले. मेघाः साब्र. रात्रौ नक्षत्राणि अपि आकाशे दृश्यन्ते, तदपि तत्र प्रतिबिम्बितानि भवन्ति जले. प्रतिबिम्बितानि दृश्यन्ते जले, घटजले. घटस्य घटः घट आकाशः तु विस्तीर्णः भवति, घटः तु लघु लघु. तत्र घटे यः जलाकाशः भासमानः भवति सः लघु भवति, लघु दृश्यते. यद्यपि लघु भवतु, तत्तु घट आकाशः एव, आकाशस्य प्रतिबिम्बः एव. जलस्य कम्पनेन किं भवति? आकाशस्य कम्पनं भवति. कम्पनम् इत्युक्ते आकाशस्य, घटस्थित आकाशस्य कम्पनं भवति. कम्पनं कम्पते, तत्तु कम्पनं न तु वास्तविकतया भवति, किन्तु इव दृश्यते. अतः यः आकाशः जले प्रतिबिम्बितः भवति, सर्वव्यापकस्य महाकाशस्य प्रतिबिम्बः एव. यद्यपि घटः लघु भवति, तस्मिन् स्थापितं जलमपि लघु एव, तत्रापि तस्मिन् आकाशे, तस्मिन् जले आकाशस्य प्रतिबिम्बः लभ्यते. जलस्य कम्पनेन आकाशः अपि कम्पते. तद्वत् दार्ष्टान्ते, इदानीं दार्ष्टान्तं पश्यतु. घटावच्छिन्नखम् इति उक्तं दृष्टान्ते. घट अवच्छिन्नखम्.
घटेन अवच्छिन्न खम आकाशम आकाशः दृष्टान्तः कूटस्थ चैतन्यम दाष्टान्तः शरीर अवच्छिन्नम साक्षी चैतन्यम कूटस्थ चैतन्यम शरीर अवच्छिन्नम चैतन्यम घटाकाशः उपाधिः जलाकाशः इति यत् त्रयम् उक्तं पूर्वं दृष्टान्ते तद्वत् दाष्टान्ते कूटस्थ चैतन्यम शरीर अवच्छिन्नम साक्षी चैतन्यम कूटस्थ चैतन्यम बुद्धिः अंतःकरणमस्ति सा उपाधिः भवति महाकाशः तत्तु पूर्ण ब्रह्म चैतन्यम दृष्टान्ते घट अवच्छिन्नकम घटस्थ जलम साब्र नक्षत्र आकाशः दाष्टान्ते कूटस्थ चैतन्यम अंतःकरणम ब्रह्म चैतन्यम घटावच्छिन्न स्थानीयं कूटस्थ चैतन्यम घटस्य अन्ते विद्यमानः आकाश घटाकाशः भवति तद्वत् अस्मिन् शरीरे शरीर अवच्छिन्न चैतन्यं साक्षी चैतन्यं घटे पूरितं जलम् उपाधिः भवति तद्वत् बुद्धिः अंतःकरणं यत् अंतःकरणं लभ्यते अस्मिन् शरीरे सा उपाधिः भवति घटे स्थापिते जले यः आकाशः दृश्यते सः जलाकाशः महाकाशस्य आभासः तद्वत् अत्र बुद्धौ प्रतिबिंबित चैतन्यं कस्य चैतन्यं ब्रह्म चैतन्यं ब्रह्म चैतन्यस्य प्रतिबिंबः लभ्यते जले प्रतिबिंबितः आकाशः जलाकाशः बुद्धौ प्रतिबिंबितं चैतन्यं चिदाभासः जीवः इति प्रत्येकम् अंशस्य विचारं कृत्वा दृष्टान्तेन कः सम्बन्धः इति सम्यक् विचार्य सम्यक् सम्बन्धं कृत्वा ज्ञातुं शक्यते दृष्टान्ते घटाकाशः उपाधिः जलाकाशः वर्तन्ते दाष्टान्ते तद्वत् साक्षी चैतन्यम् उपाधिः चिदाभासः वर्तन्ते जलाकाशः जलस्य धर्मान् जलाकाशः यथा जलाकाशः जलस्य कंपनेन यथा आकाशस्य कंपनं दृश्यते तद्वत् आत्मनि आरोप्य यथा जलाकाशः जलस्य धर्मान् आत्मनि आरोप्य भ्रान्तः भवति तथा एव जीवः अपि जीवः इत्युक्ते चिदाभासः बुद्धेः धर्मान् सुख दुःख कर्तृत्वादीन् धर्मान् आरोप्य संसरति तदेव आचार्यस्य वचनं जलाकाशस्य या वास्तविका स्थितिः अस्ति वास्तविका स्थितिः तु घटाकाशरूपेण महाकाशरूपेण वर्तते न तु प्रतिबिम्बितरूपेण अतः उक्तं घटावच्छिन्नके घट अवच्छिन्नके घट परिमित आकाशे घटेन वेष्टिते आकाशांशे स्थापिते जले इत्यर्थः घट अवच्छिन्नके
conditioned by, limited by gata avachinna ke akasha. Gata avachinnaha, gatavachinnah, gatavachinnam tat kham akashah, gatavachinna akasham akashah, gatavachinnakam tasmin gate, tasmin in that gata which is conditioned by, which is limited by gata, which akasha which is limited by gata. Akasha is sarvavyapi mahakasha, but that akasha is limited by the walls of the pot. In that gata neeram jalam asti, tasmin jale, tasmin tatra, tatra is yat tatra yaha akashah tatra tasmin gatastite jale pratibimbitam, it is reflected. Sabra nakshatra, sabra nakshatra compound, nakshatra napumsakalinga. Sabra nakshatra is abrehi nakshatrehi sahitaha. Abra is mega. Megaihi vartate sabram. Nakshatrehi saha vartate sa nakshatram. But the compound is abrani cha nakshatrani, abra nakshatrani. Taihi saha vartate sabra nakshatram. It qualifies akasha, therefore bahuri samasa. Sabra nakshatra akashaha. So saha pura bahuvri. Taihi saha vartate. Kaihi abra nakshatrehi saha vartate. Sabra nakshatraha akashaha. So akasha which is vistirnam, and akasha which is with akasha which is with abra, the clouds, and the nakshatra, the stars, which are reflected in the water kept in the pot. Jale pratibimbita akasha, that akasha is jalakasha. Iti iryate, iti udiryate. So that akasha which is obtained in the water in the pot, that akasha is with the clouds, abra is clouds, nakshatra stars. So the akasha which is with the clouds and the water obtained as reflection in the water obtained in the pot is jalakasha iti iryate. So drishtanta and dashtanta. This is drishtanta jalakasha. Similarly, dashtanta we can connect. What are the three things? Jalakasha, when we say, what are the things involved in the jalakasha? One is gata. So gata pot is there. What does the pot do? Pot conditions the akasha. So gatakasha. There is space obtained in the pot, gatakasha. In the pot, now the pot is filled with the water, and the water is upadhi for the reflection of the akasha, which akasha with clouds and nakshatra. So that akasha, that is mahakasha, that is obtained in the water as reflection. That is jalakasha. So similarly, the dashtanta, the chaitanyam, sakshi chaitanyam, which is avachinnam by the shariram. That is kutastha chaitanyam. Upadhi is buddhi, antakarnam is upadhi. Sabra nakshatram akasha is Brahma chaitanyam. That is Brahma chaitanyam. That Brahma chaitanyam which is Sabra nakshatra akasha. Ahakasha is Brahma chaitanyam. Now in the jala, water, obtained in the pot, there is reflection of the akasha, that jalakasha. That jalakasha in the dashtanta is jivaha chidavasaha buddho pratimbitam chaitanyam chidavasa jivaha. Compare with the dashtanta. Understand dashtanta is the tatparyam. Through drishtanta, dashtanta has to be understood. 4 types of akasha. Among the 4 types of akasha, what is jalakasha is explained in this shloka. And this jalakasha is jale pratibimbita akasha jalakasha. Buddha pratibimbita chaitanyam, that is chidabhasaha jivaha. That is a comparison. Buddha pratibimbita chaitanyam. So therefore,
Jivaha, the Chidabasaha, Jalakasha Staniyaha Jivaha. Remember this Vakya. Important. Then only other shlokas can be understood. All are explanation of the Dashtanta with the Dashtanta we have to connect. Jalakasha Staniyaha Jivaha. Jala, where is the Jala? In the water. Where is the Jala? In the pot. The water which is obtained in the pot, in which there is reflection of the Akasha, Sabra Nakshatra Akasha, Mahakasha. In the water, the pot. The pot is now the pot can be compared to a Shariram, and the water can become compared to a Buddhi. In the water there is reflection of the Mahakasha. So therefore that Chaitanyam, that is Shariravacchinna Chaitanya, that is Kutasa Chaitanyam, Upadhi is Antakaranam, and Brahma Chaitanyam, which is reflected in the Buddhi, that is Jivaha. So therefore, Jalakasha Staniyaha Jivaha. Now, Tika. Gata avachinnasya gatakashasya tadanavachinnasya cha mahakashasya prasiddhatvat tau vihaya prasiddham jalakasham vitpadayati. Gata avachinnasya gatakashasya tadanavachinnasya mahakashasya. These are prasiddha. Two akashas are prasiddha. Gatakasha and Mahakasha. Mahakasha is Anavachinnaha Akasha Mahakasha. Akasha which is not conditioned by any Upadhi. That is Mahakasha. The space which is obtained, Sarva Vyapi. Gatavachinna Akasha, Gatakasha. That Akasha which is conditioned by the walls of the pot, by the pot. That is Gatakasha. They are Prasiddho. Therefore, Tau Vihaya. Accepting these two are Prasiddham. Therefore, Acharya explains what is Jalakasha with a new term. So, Mahakashaha kaha iti janimaha. Gatakashaha kaha iti vayam janimaha. Jalakasha kaha iti yukte gate sthite jale yaha akashaha pratibhimbitaha bhavati saha akashaha jalakashaha iti drishtanta. Acharya Jalakasham vitpadayati Gatavachinne iti. Gatavachinne akashe yat udakam asti. In the akasha, in the space which is obtained by the condition walls of the pot, in that space udakam asti, water is there. In that water, tatra tasmin jale pratibhimbitaha, reflected. What is reflected? Abra nakshatra sagita akashaha. Sabra nakshatra akashaha. Sabra nakshatra is Visheshana to Akasha. It's Bhagaviki. As I told, Abra nakshatrehi saha vartate iti Sabra nakshatram. But Akasha is pulling a shabda. Therefore, Sabra nakshatraha akashaha. So, Sabra nakshatra, Abra nakshatra sagita akashaha, Jalakashaha iti uchyate. That is what Jalakasha is. Jalakasha iti udiryate katyate. So, Jale pratibhimbitaha. Where is the Jalam? The Jalam in the pot. And there is another Jalam is there, which is Megha Jalam. The water droplets obtained in the cloud. That is Megha Akasha. Another Akasha is there. Megha Akasha in the Drishtanta. That Acharya tells in the next shloka. So 4 types of Akasha. Mahakasha and Gatakasha. Mahakasha, Mahakasha asti, Gatakasha asti. That we don't require any explanation. It is clear. What is Jalakasha? That is said in this shloka 19th. What is Meghakasha? Otherwise Abrakam. That is said in the 20th shloka. These are the explanation of the Drishtanta.
So Drishtanta we can connect with Dashtanta also. So Jalakasha is Akasha which is obtained as reflection in the water of the pot. Meghakasha is Akasha which is obtained in the water droplets of the cloud. That is Meghakasha. We will see that in the next class. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadah. धन्यवादः जी। धन्यवादः जी। धन्यवादः शास्त्री। धन्यवाद।